नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रस्य सेलिब्रिटी अथवा यशस्वी विभागे ब्रांड अथवा वाणिज्यमुद्रा विभागे प्रथमस्थानं क्रिकेट राजा विराट कोहली अलञ्चकार। क्रोल इति अन्ताराष्ट्र धनकार्यस्थापनस्य वृत्तान्तमनुसृत्य अस्य वाणिज्यमुद्रा मूल्यम् अद्यतनवर्षे 1,200,1 डॉलर अस्ति। अतीतवर्षाणि अपेक्षया अद्य सम्प्रति $4 मिलियन मूल्यस्य वर्धनम् अस्ति। द्वितीयस्थानयोः बॉलीवुड अभिनेतारौ रणवीर सिंह शाहरुख खान च। चतुर्थस्थाने बॉलीवुड वनिता चलचित्र तारं आलिया भट्ट च प्राप्ता अस्ति। पंचमस्थाने क्रिकेट इतिहासं सचिन तेंडुलकर महोदयश्च अलङ्कृतवान्। केन्द्र सर्वकारः ग्रूप बी ग्रूप सी कर्मकरेभ्यः 30 दिनानां वेतनं बोनस् रूपेण दातुं प्रख्यापनं कृतवान् आसीत्। एषा संख्या च 7,000 रूप्यकाणि यावत् भविता। षण्मासम् अनुस्यूततया कर्मनिरतान् कर्मकरान् एव इदमानुकूल्यं लभेयुः। 25,200 मार्च मासस्य अन्तिमदिनस्य पश्चात् त्यागपत्रं कृतानां विरमितानां मृतानां कृते च बोनस् आनुकूल्यं लभेयुः। धन्यवादः।